श्रीगणेशाय नमः। अथ श्री लक्ष्मी नृसिंह मंगलस्तोत्र। अपार करुणा सिंधो निवारण परानिमान् विदारय हिरण्याक्ष विदारण नखायुधैः सर्ववेदान्तवेद्याय कारणाय महात्मने सर्वलोकशरण्याय श्रीनृसिंहाय मङ्गलम्। शेषिने सर्ववस्तूनां वाञ्छितार्थप्रदायिने संश्रितानां सदा भूयात् श्रीनृसिंहाय मङ्गलम्। पवित्राणां पवित्राय प्रापकाय फलात्मने भद्राणामपि भद्राय श्रीनृसिंहाय मङ्गलम्। आदिवनषट्कोपाख्यैर्मुनिवर्यैर्महात्मभिः समर्चिताय नित्याय श्रीनृसिंहाय मङ्गलम्। जगज्जन्मादिलक्ष्याय स्वेच्छास्वीकृतमूर्तये विध्वस्ताखिलहेयाय श्रीनृसिंहाय मङ्गलम्। ज्ञानानन्दस्वरूपाय ज्ञानशक्त्यादिसिन्धवे बन्धवे सर्वलोकानां श्रीनृसिंहाय मङ्गलम्। कायाधवपरित्राण भावितस्तम्भजन्मने ब्रह्मेन्द्रादिस्तुताय स्यात् श्रीनृसिंहाय मङ्गलम्। गुणलेशविहीनस्य सर्वहेयास्पदस्य मे मंक्षुक्षन्त्रेऽप्यनन्तान् स्यात् श्रीनृसिंहाय मङ्गलम्। श्रीनिवासयतीन्द्रोक्तम् लक्ष्मीन्द्रिहरिमङ्गलम्। ये पठन्ति महात्मानस्तेषां भूयात्तु मङ्गलम्। श्रीलक्ष्मीनृसिंह देवार्पणमस्तु। अपार करुणा सिंधो निवारण परानिमान् विदारय हिरण्याक्ष विदारण नखायुधैः सर्ववेदान्तवेद्याय कारणाय महात्मने सर्वलोकशरण्याय श्रीनृसिंहाय मङ्गलम्। शेषिने सर्ववस्तूनां वाञ्छितार्थप्रदायिने संश्रितानां सदा भूयात् श्रीनृसिंहाय मङ्गलम्। पवित्राणां पवित्राय प्रापकाय फलात्मने भद्राणामपि भद्राय श्रीनृसिंहाय मङ्गलम्। आदिवनषट्कोपाख्यैर्मुनिवर्यैर्महात्मभिः समर्चिताय नित्याय श्रीनृसिंहाय मङ्गलम्। जगज्जन्मादिलक्ष्याय स्वेच्छास्वीकृतमूर्तये विध्वस्ताखिलहेयाय श्रीनृसिंहाय मङ्गलम्। ज्ञानानन्दस्वरूपाय ज्ञानशक्त्यादिसिन्धवे बन्धवे सर्वलोकानां श्रीनृसिंहाय मङ्गलम्।
कायाधवपरित्राण भावितस्तम्भजन्मने ब्रह्मेन्द्रादिस्तुताय स्यात् श्रीनृसिंहाय मङ्गलम् गुणलेशविहीनस्य सर्वहेयास्पदस्य मे मंक्षुक्षन्त्रेऽप्यनन्तान् स्यात् श्रीनृसिंहाय मङ्गलम् श्रीनिवासयतीन्द्रोक्तम् लक्ष्मीन्द्रिहरिमङ्गलम् ये पठन्ति महात्मानस्तेषां भूयात्तु मङ्गलम् श्रीलक्ष्मीनृसिंह देवार्पणमस्तु। अपार करुणा सिन्धो निवारणपरानिमान् विदारय हिरण्याक्ष विदारणनखायुधैः सर्ववेदान्तवेद्याय कारणाय महात्मने सर्वलोकशरण्याय श्रीनृसिंहाय मङ्गलम् शेषिने सर्ववस्तूनां वाञ्छितार्थप्रदायिने संश्रितानां सदा भूयात् श्रीनृसिंहाय मङ्गलम् पवित्राणां पवित्राय प्रापकाय फलात्मने भद्राणामपि भद्राय श्रीनृसिंहाय मङ्गलम् आदिवनषट्कोपाख्यैर्मुनिवर्यैर्महात्मभिः समर्चिताय नित्याय श्रीनृसिंहाय मङ्गलम् जगज्जन्मादिलक्ष्याय स्वेच्छास्वीकृतमूर्तये विध्वस्ताखिलहेयाय श्रीनृसिंहाय मङ्गलम् ज्ञानानन्दस्वरूपाय ज्ञानशक्त्यादिसिन्धवे बन्धवे सर्वलोकानां श्रीनृसिंहाय मङ्गलम् कायाधवपरित्राण भावितस्तम्भजन्मने ब्रह्मेन्द्रादिस्तुताय स्यात् श्रीनृसिंहाय मङ्गलम् गुणलेशविहीनस्य सर्वहेयास्पदस्य मे मंक्षुक्षन्त्रेऽप्यनन्तान् स्यात् श्रीनृसिंहाय मङ्गलम् श्रीनिवासयतीन्द्रोक्तम् लक्ष्मीन्द्रिहरिमङ्गलम् ये पठन्ति महात्मानस्तेषां भूयात्तु मङ्गलम् श्रीलक्ष्मीनृसिंह देवार्पणमस्तु। अपार करुणा सिन्धो निवारणपरानिमान् विदारय हिरण्याक्ष विदारणनखायुधैः सर्ववेदान्तवेद्याय कारणाय महात्मने सर्वलोकशरण्याय श्रीनृसिंहाय मङ्गलम् शेषिने सर्ववस्तूनां वाञ्छितार्थप्रदायिने संश्रितानां सदा भूयात् श्रीनृसिंहाय मङ्गलम् पवित्राणां पवित्राय प्रापकाय फलात्मने भद्राणामपि भद्राय श्रीनृसिंहाय मङ्गलम् आदिवनषट्कोपाख्यैर्मुनिवर्यैर्महात्मभिः
समर्चिताय नित्याय श्रीनृसिंहाय मङ्गलम् जगज्जन्मादिलक्ष्याय स्वेच्छास्वीकृतमूर्तये विध्वस्ताखिलहेयाय श्रीनृसिंहाय मङ्गलम् ज्ञानानन्दस्वरूपाय ज्ञानशक्त्यादिसिन्धवे बन्धवे सर्वलोकानां श्रीनृसिंहाय मङ्गलम् कायाधवपरित्राण भावितस्तम्भजन्मने ब्रह्मेन्द्रादिस्तुताय स्यात् श्रीनृसिंहाय मङ्गलम् गुणलेशविहीनस्य सर्वहेयास्पदस्य मे मंक्षुक्षन्त्रेऽप्यनन्तान् स्यात् श्रीनृसिंहाय मङ्गलम् श्रीनिवासयतीन्द्रोक्तम् लक्ष्मीन्द्रिहरिमङ्गलम् ये पठन्ति महात्मानस्तेषां भूयात्तु मङ्गलम् श्रीलक्ष्मीनृसिंह देवार्पणमस्तु। अपार करुणा सिन्धो निवारणपरानिमान् विदारय हिरण्याक्ष विदारणनखायुधैः सर्ववेदान्तवेद्याय कारणाय महात्मने सर्वलोकशरण्याय श्रीनृसिंहाय मङ्गलम् शेषिने सर्ववस्तूनां वाञ्छितार्थप्रदायिने संश्रितानां सदा भूयात् श्रीनृसिंहाय मङ्गलम् पवित्राणां पवित्राय प्रापकाय फलात्मने भद्राणामपि भद्राय श्रीनृसिंहाय मङ्गलम् आदिवनषट्कोपाख्यैर्मुनिवर्यैर्महात्मभिः समर्चिताय नित्याय श्रीनृसिंहाय मङ्गलम् जगज्जन्मादिलक्ष्याय स्वेच्छास्वीकृतमूर्तये विध्वस्ताखिलहेयाय श्रीनृसिंहाय मङ्गलम् ज्ञानानन्दस्वरूपाय ज्ञानशक्त्यादिसिन्धवे बन्धवे सर्वलोकानां श्रीनृसिंहाय मङ्गलम् कायाधवपरित्राण भावितस्तम्भजन्मने ब्रह्मेन्द्रादिस्तुताय स्यात् श्रीनृसिंहाय मङ्गलम् गुणलेशविहीनस्य सर्वहेयास्पदस्य मे मंक्षुक्षन्त्रेऽप्यनन्तान् स्यात् श्रीनृसिंहाय मङ्गलम् श्रीनिवासयतीन्द्रोक्तम् लक्ष्मीन्द्रिहरिमङ्गलम् ये पठन्ति महात्मानस्तेषां भूयात्तु मङ्गलम् श्रीलक्ष्मीनृसिंह देवार्पणमस्तु। अपार करुणा सिन्धो निवारणपरानिमान् विदारय हिरण्याक्ष विदारणनखायुधैः सर्ववेदान्तवेद्याय कारणाय महात्मने सर्वलोकशरण्याय श्रीनृसिंहाय मङ्गलम्
शेषिने सर्ववस्तूनां वाञ्छितार्थप्रदायिने संश्रितानां सदा भूयात् श्रीनृसिंहाय मङ्गलम्। पवित्राणां पवित्राय प्रापकाय फलात्मने भद्राणामपि भद्राय श्रीनृसिंहाय मङ्गलम्। आदिवनषट्कोपाख्यैर्मुनिवर्यैर्महात्मभिः समर्चिताय नित्याय श्रीनृसिंहाय मङ्गलम्। जगज्जन्मादिलक्ष्याय स्वेच्छास्वीकृतमूर्तये विध्वस्ताखिलहेयाय श्रीनृसिंहाय मङ्गलम्। ज्ञानानन्दस्वरूपाय ज्ञानशक्त्यादिसिन्धवे बन्धवे सर्वलोकानां श्रीनृसिंहाय मङ्गलम्। कायाधवपरित्राण भावितस्तम्भजन्मने ब्रह्मेन्द्रादिस्तुताय स्यात् श्रीनृसिंहाय मङ्गलम्। गुणलेशविहीनस्य सर्वहेयास्पदस्य मे मंक्षुक्षन्त्रेऽप्यनन्तान् स्यात् श्रीनृसिंहाय मङ्गलम्। श्रीनिवासयतीन्द्रोक्तम् लक्ष्मीन्द्रिहरिमङ्गलम्। ये पठन्ति महात्मानस्तेषां भूयात्तु मङ्गलम्। श्रीलक्ष्मीनृसिंह देवार्पणमस्तु। अपार करुणा सिन्धो निवारणपरानिमान् विदारय हिरण्याक्ष विदारणनखायुधैः सर्ववेदान्तवेद्याय कारणाय महात्मने सर्वलोकशरण्याय श्रीनृसिंहाय मङ्गलम्। शेषिने सर्ववस्तूनां वाञ्छितार्थप्रदायिने संश्रितानां सदा भूयात् श्रीनृसिंहाय मङ्गलम्। पवित्राणां पवित्राय प्रापकाय फलात्मने भद्राणामपि भद्राय श्रीनृसिंहाय मङ्गलम्। आदिवनषट्कोपाख्यैर्मुनिवर्यैर्महात्मभिः समर्चिताय नित्याय श्रीनृसिंहाय मङ्गलम्। जगज्जन्मादिलक्ष्याय स्वेच्छास्वीकृतमूर्तये विध्वस्ताखिलहेयाय श्रीनृसिंहाय मङ्गलम्। ज्ञानानन्दस्वरूपाय ज्ञानशक्त्यादिसिन्धवे बन्धवे सर्वलोकानां श्रीनृसिंहाय मङ्गलम्। कायाधवपरित्राण भावितस्तम्भजन्मने ब्रह्मेन्द्रादिस्तुताय स्यात् श्रीनृसिंहाय मङ्गलम्। गुणलेशविहीनस्य सर्वहेयास्पदस्य मे मंक्षुक्षन्त्रेऽप्यनन्तान् स्यात् श्रीनृसिंहाय मङ्गलम्। श्रीनिवासयतीन्द्रोक्तम् लक्ष्मीन्द्रिहरिमङ्गलम्।
ये पठन्ति महात्मानस्तेषां भूयात्तु मङ्गलम्। श्रीलक्ष्मी नृसिंह देवार्पणमस्तु। अपार करुणा सिन्धो निवारण परानिमान्। विदारय हिरण्याक्ष विदारण नखायुधैः। सर्ववेदान्तवेद्याय कारणाय महात्मने। सर्वलोकशरण्याय श्रीनृसिंहाय मङ्गलम्। शेषिने सर्ववस्तूनां वाञ्छितार्थप्रदायिने। संश्रितानां सदा भूयात् श्रीनृसिंहाय मङ्गलम्। पवित्राणां पवित्राय प्रापकाय फलात्मने। भद्राणामपि भद्राय श्रीनृसिंहाय मङ्गलम्। आदिवनषट्कोपाख्यैर्मुनिवर्यैर्महात्मभिः समर्चिताय नित्याय श्रीनृसिंहाय मङ्गलम्। जगज्जन्मादिलक्ष्याय स्वेच्छास्वीकृतमूर्तये। विध्वस्ताखिलहेयाय श्रीनृसिंहाय मङ्गलम्। ज्ञानानन्दस्वरूपाय ज्ञानशक्त्यादिसिन्धवे। बन्धवे सर्वलोकानां श्रीनृसिंहाय मङ्गलम्। कायाधवपरित्राण भावितस्तम्भजन्मने। ब्रह्मेन्द्रादिस्तुताय स्यात् श्रीनृसिंहाय मङ्गलम्। गुणलेशविहीनस्य सर्वहेयास्पदस्य मे। मंक्षुक्षन्त्रेऽप्यनन्तान् स्यात् श्रीनृसिंहाय मङ्गलम्। श्रीनिवासयतीन्द्रोक्तम् लक्ष्मीन्द्रिहरिमङ्गलम्। ये पठन्ति महात्मानस्तेषां भूयात्तु मङ्गलम्। श्रीलक्ष्मी नृसिंह देवार्पणमस्तु। अपार करुणा सिन्धो निवारण परानिमान्। विदारय हिरण्याक्ष विदारण नखायुधैः। सर्ववेदान्तवेद्याय कारणाय महात्मने। सर्वलोकशरण्याय श्रीनृसिंहाय मङ्गलम्। शेषिने सर्ववस्तूनां वाञ्छितार्थप्रदायिने। संश्रितानां सदा भूयात् श्रीनृसिंहाय मङ्गलम्। पवित्राणां पवित्राय प्रापकाय फलात्मने। भद्राणामपि भद्राय श्रीनृसिंहाय मङ्गलम्। आदिवनषट्कोपाख्यैर्मुनिवर्यैर्महात्मभिः समर्चिताय नित्याय श्रीनृसिंहाय मङ्गलम्। जगज्जन्मादिलक्ष्याय स्वेच्छास्वीकृतमूर्तये। विध्वस्ताखिलहेयाय श्रीनृसिंहाय मङ्गलम्। ज्ञानानन्दस्वरूपाय ज्ञानशक्त्यादिसिन्धवे। बन्धवे सर्वलोकानां श्रीनृसिंहाय मङ्गलम्।
कायाधवपरित्राण भावितस्तम्भजन्मने ब्रह्मेन्द्रादिस्तुताय स्यात् श्रीनृसिंहाय मङ्गलम् गुणलेशविहीनस्य सर्वहेयास्पदस्य मे मंक्षुक्षन्त्रेऽप्यनन्तान् स्यात् श्रीनृसिंहाय मङ्गलम् श्रीनिवासयतीन्द्रोक्तम् लक्ष्मीन्द्रिहरिमङ्गलम् ये पठन्ति महात्मानस्तेषां भूयात्तु मङ्गलम् श्रीलक्ष्मीनृसिंह देवार्पणमस्तु। अपार करुणा सिन्धो निवारणपरानिमान् विदारय हिरण्याक्ष विदारणनखायुधैः सर्ववेदान्तवेद्याय कारणाय महात्मने सर्वलोकशरण्याय श्रीनृसिंहाय मङ्गलम् शेषिने सर्ववस्तूनां वाञ्छितार्थप्रदायिने संश्रितानां सदा भूयात् श्रीनृसिंहाय मङ्गलम् पवित्राणां पवित्राय प्रापकाय फलात्मने भद्राणामपि भद्राय श्रीनृसिंहाय मङ्गलम् आदिवनषट्कोपाख्यैर्मुनिवर्यैर्महात्मभिः समर्चिताय नित्याय श्रीनृसिंहाय मङ्गलम् जगज्जन्मादिलक्ष्याय स्वेच्छास्वीकृतमूर्तये विध्वस्ताखिलहेयाय श्रीनृसिंहाय मङ्गलम् ज्ञानानन्दस्वरूपाय ज्ञानशक्त्यादिसिन्धवे बन्धवे सर्वलोकानां श्रीनृसिंहाय मङ्गलम् कायाधवपरित्राण भावितस्तम्भजन्मने ब्रह्मेन्द्रादिस्तुताय स्यात् श्रीनृसिंहाय मङ्गलम् गुणलेशविहीनस्य सर्वहेयास्पदस्य मे मंक्षुक्षन्त्रेऽप्यनन्तान् स्यात् श्रीनृसिंहाय मङ्गलम् श्रीनिवासयतीन्द्रोक्तम् लक्ष्मीन्द्रिहरिमङ्गलम् ये पठन्ति महात्मानस्तेषां भूयात्तु मङ्गलम् श्रीलक्ष्मीनृसिंह देवार्पणमस्तु। अपार करुणा सिन्धो निवारणपरानिमान् विदारय हिरण्याक्ष विदारणनखायुधैः सर्ववेदान्तवेद्याय कारणाय महात्मने सर्वलोकशरण्याय श्रीनृसिंहाय मङ्गलम् शेषिने सर्ववस्तूनां वाञ्छितार्थप्रदायिने संश्रितानां सदा भूयात् श्रीनृसिंहाय मङ्गलम् पवित्राणां पवित्राय प्रापकाय फलात्मने भद्राणामपि भद्राय श्रीनृसिंहाय मङ्गलम् आदिवनषट्कोपाख्यैर्मुनिवर्यैर्महात्मभिः
समर्चिताय नित्याय श्रीनृसिंहाय मङ्गलम् जगज्जन्मादिलक्ष्याय स्वेच्छास्वीकृतमूर्तये विध्वस्ताखिलहेयाय श्रीनृसिंहाय मङ्गलम् ज्ञानानन्दस्वरूपाय ज्ञानशक्त्यादिसिन्धवे बन्धवे सर्वलोकानां श्रीनृसिंहाय मङ्गलम् कायाधवपरित्राण भावितस्तम्भजन्मने ब्रह्मेन्द्रादिस्तुताय स्यात् श्रीनृसिंहाय मङ्गलम् गुणलेशविहीनस्य सर्वहेयास्पदस्य मे मंक्षुक्षन्त्रेऽप्यनन्तान् स्यात् श्रीनृसिंहाय मङ्गलम् श्रीनिवासयतीन्द्रोक्तम् लक्ष्मीन्द्रिहरिमङ्गलम् ये पठन्ति महात्मानस्तेषां भूयात्तु मङ्गलम् श्रीलक्ष्मीनृसिंह देवार्पणमस्तु। अपार करुणा सिन्धो निवारणपरानिमान् विदारय हिरण्याक्ष विदारणनखायुधैः सर्ववेदान्तवेद्याय कारणाय महात्मने सर्वलोकशरण्याय श्रीनृसिंहाय मङ्गलम् शेषिने सर्ववस्तूनां वाञ्छितार्थप्रदायिने संश्रितानां सदा भूयात् श्रीनृसिंहाय मङ्गलम् पवित्राणां पवित्राय प्रापकाय फलात्मने भद्राणामपि भद्राय श्रीनृसिंहाय मङ्गलम् आदिवणषट्कोपाख्यैर्मुनिवर्यैर्महात्मभिः समर्चिताय नित्याय श्रीनृसिंहाय मङ्गलम् जगज्जन्मादिलक्ष्याय स्वेच्छास्वीकृतमूर्तये विध्वस्ताखिलहेयाय श्रीनृसिंहाय मङ्गलम् ज्ञानानन्दस्वरूपाय ज्ञानशक्त्यादिसिन्धवे बन्धवे सर्वलोकानां श्रीनृसिंहाय मङ्गलम् कायाधवपरित्राण भावितस्तम्भजन्मने ब्रह्मेन्द्रादिस्तुताय स्यात् श्रीनृसिंहाय मङ्गलम् गुणलेशविहीनस्य सर्वहेयास्पदस्य मे मंक्षुक्षन्त्रेऽप्यनन्तान् स्यात् श्रीनृसिंहाय मङ्गलम् श्रीनिवासयतीन्द्रोक्तम् लक्ष्मीन्द्रिहरिमङ्गलम् ये पठन्ति महात्मानस्तेषां भूयात्तु मङ्गलम् श्रीलक्ष्मीनृसिंह देवार्पणमस्तु। अपार करुणा सिन्धो निवारणपरानिमान् विदारय हिरण्याक्ष विदारणनखायुधैः सर्ववेदान्तवेद्याय कारणाय महात्मने सर्वलोकशरण्याय श्रीनृसिंहाय मङ्गलम्
शेषिने सर्ववस्तूनां वाञ्छितार्थप्रदायिने संश्रितानां सदा भूयात् श्रीनृसिंहाय मङ्गलम्। पवित्राणां पवित्राय प्रापकाय फलात्मने भद्राणामपि भद्राय श्रीनृसिंहाय मङ्गलम्। आदिवनषट्कोपाख्यैर्मुनिवर्यैर्महात्मभिः समर्चिताय नित्याय श्रीनृसिंहाय मङ्गलम्। जगज्जन्मादिलक्ष्याय स्वेच्छास्वीकृतमूर्तये विध्वस्ताखिलहेयाय श्रीनृसिंहाय मङ्गलम्। ज्ञानानन्दस्वरूपाय ज्ञानशक्त्यादिसिन्धवे बन्धवे सर्वलोकानां श्रीनृसिंहाय मङ्गलम्। कायाधवपरित्राण भावितस्तम्भजन्मने ब्रह्मेन्द्रादिस्तुताय स्यात् श्रीनृसिंहाय मङ्गलम्। गुणलेशविहीनस्य सर्वहेयास्पदस्य मे मंक्षुक्षन्त्रेऽप्यनन्तान् स्यात् श्रीनृसिंहाय मङ्गलम्। श्रीनिवासयतीन्द्रोक्तम् लक्ष्मीन्द्रिहरिमङ्गलम्। ये पठन्ति महात्मानस्तेषां भूयात्तु मङ्गलम्। श्रीलक्ष्मीनृसिंह देवार्पणमस्तु। अपार करुणा सिन्धो निवारणपरानिमान् विदारय हिरण्याक्ष विदारणनखायुधैः सर्ववेदान्तवेद्याय कारणाय महात्मने सर्वलोकशरण्याय श्रीनृसिंहाय मङ्गलम्। शेषिने सर्ववस्तूनां वाञ्छितार्थप्रदायिने संश्रितानां सदा भूयात् श्रीनृसिंहाय मङ्गलम्। पवित्राणां पवित्राय प्रापकाय फलात्मने भद्राणामपि भद्राय श्रीनृसिंहाय मङ्गलम्। आदिवनषट्कोपाख्यैर्मुनिवर्यैर्महात्मभिः समर्चिताय नित्याय श्रीनृसिंहाय मङ्गलम्। जगज्जन्मादिलक्ष्याय स्वेच्छास्वीकृतमूर्तये विध्वस्ताखिलहेयाय श्रीनृसिंहाय मङ्गलम्। ज्ञानानन्दस्वरूपाय ज्ञानशक्त्यादिसिन्धवे बन्धवे सर्वलोकानां श्रीनृसिंहाय मङ्गलम्। कायाधवपरित्राण भावितस्तम्भजन्मने ब्रह्मेन्द्रादिस्तुताय स्यात् श्रीनृसिंहाय मङ्गलम्। गुणलेशविहीनस्य सर्वहेयास्पदस्य मे मंक्षुक्षन्त्रेऽप्यनन्तान् स्यात् श्रीनृसिंहाय मङ्गलम्। श्रीनिवासयतीन्द्रोक्तम् लक्ष्मीन्द्रिहरिमङ्गलम्।
ये पठन्ति महात्मानस्तेषां भूयात्तु मङ्गलम्। श्रीलक्ष्मी नृसिंह देवार्पणमस्तु। अपार करुणा सिन्धो निवारणपरानिमान् विदारय हिरण्याक्ष विदारणनखायुधैः सर्ववेदान्तवेद्याय कारणाय महात्मने सर्वलोकशरण्याय श्रीनृसिंहाय मङ्गलम्। शेषिने सर्ववस्तूनां वाञ्छितार्थप्रदायिने संश्रितानां सदा भूयात् श्रीनृसिंहाय मङ्गलम्। पवित्राणां पवित्राय प्रापकाय फलात्मने भद्राणामपि भद्राय श्रीनृसिंहाय मङ्गलम्। आदिवणषट्कोपाख्यैर्मुनिवर्यैर्महात्मभिः समर्चिताय नित्याय श्रीनृसिंहाय मङ्गलम्। जगज्जन्मादिलक्ष्याय स्वेच्छास्वीकृतमूर्तये विध्वस्ताखिलहेयाय श्रीनृसिंहाय मङ्गलम्। ज्ञानानन्दस्वरूपाय ज्ञानशक्त्यादिसिन्धवे बन्धवे सर्वलोकानां श्रीनृसिंहाय मङ्गलम्। कायाधवपरित्राण भावितस्तम्भजन्मने ब्रह्मेन्द्रादिस्तुताय स्यात् श्रीनृसिंहाय मङ्गलम्। गुणलेशविहीनस्य सर्वहेयास्पदस्य मे मंक्षुक्षन्त्रेऽप्यनन्तान् स्यात् श्रीनृसिंहाय मङ्गलम्। श्रीनिवासयतीन्द्रोक्तम् लक्ष्मीन्द्रिहरिमङ्गलम्। ये पठन्ति महात्मानस्तेषां भूयात्तु मङ्गलम्। श्रीलक्ष्मी नृसिंह देवार्पणमस्तु। अपार करुणा सिन्धो निवारणपरानिमान् विदारय हिरण्याक्ष विदारणनखायुधैः सर्ववेदान्तवेद्याय कारणाय महात्मने सर्वलोकशरण्याय श्रीनृसिंहाय मङ्गलम्। शेषिने सर्ववस्तूनां वाञ्छितार्थप्रदायिने संश्रितानां सदा भूयात् श्रीनृसिंहाय मङ्गलम्। पवित्राणां पवित्राय प्रापकाय फलात्मने भद्राणामपि भद्राय श्रीनृसिंहाय मङ्गलम्। आदिवणषट्कोपाख्यैर्मुनिवर्यैर्महात्मभिः समर्चिताय नित्याय श्रीनृसिंहाय मङ्गलम्। जगज्जन्मादिलक्ष्याय स्वेच्छास्वीकृतमूर्तये विध्वस्ताखिलहेयाय श्रीनृसिंहाय मङ्गलम्। ज्ञानानन्दस्वरूपाय ज्ञानशक्त्यादिसिन्धवे बन्धवे सर्वलोकानां श्रीनृसिंहाय मङ्गलम्।
कायाधवपरित्राण भावितस्तम्भजन्मने ब्रह्मेन्द्रादिस्तुताय स्यात् श्रीनृसिंहाय मङ्गलम् गुणलेशविहीनस्य सर्वहेयास्पदस्य मे मंक्षुक्षन्त्रेऽप्यनन्तान् स्यात् श्रीनृसिंहाय मङ्गलम् श्रीनिवासयतीन्द्रोक्तम् लक्ष्मीन्द्रिहरिमङ्गलम् ये पठन्ति महात्मानस्तेषां भूयात्तु मङ्गलम् श्रीलक्ष्मीनृसिंह देवार्पणमस्तु। अपार करुणा सिन्धो निवारणपरानिमान् विदारय हिरण्याक्ष विदारणनखायुधैः सर्ववेदान्तवेद्याय कारणाय महात्मने सर्वलोकशरण्याय श्रीनृसिंहाय मङ्गलम् शेषिने सर्ववस्तूनां वाञ्छितार्थप्रदायिने संश्रितानां सदा भूयात् श्रीनृसिंहाय मङ्गलम् पवित्राणां पवित्राय प्रापकाय फलात्मने भद्राणामपि भद्राय श्रीनृसिंहाय मङ्गलम् आदिवनषट्कोपाख्यैर्मुनिवर्यैर्महात्मभिः समर्चिताय नित्याय श्रीनृसिंहाय मङ्गलम् जगज्जन्मादिलक्ष्याय स्वेच्छास्वीकृतमूर्तये विध्वस्ताखिलहेयाय श्रीनृसिंहाय मङ्गलम् ज्ञानानन्दस्वरूपाय ज्ञानशक्त्यादिसिन्धवे बन्धवे सर्वलोकानां श्रीनृसिंहाय मङ्गलम् कायाधवपरित्राण भावितस्तम्भजन्मने ब्रह्मेन्द्रादिस्तुताय स्यात् श्रीनृसिंहाय मङ्गलम् गुणलेशविहीनस्य सर्वहेयास्पदस्य मे मंक्षुक्षन्त्रेऽप्यनन्तान् स्यात् श्रीनृसिंहाय मङ्गलम् श्रीनिवासयतीन्द्रोक्तम् लक्ष्मीन्द्रिहरिमङ्गलम् ये पठन्ति महात्मानस्तेषां भूयात्तु मङ्गलम् श्रीलक्ष्मीनृसिंह देवार्पणमस्तु। अपार करुणा सिन्धो निवारणपरानिमान् विदारय हिरण्याक्ष विदारणनखायुधैः सर्ववेदान्तवेद्याय कारणाय महात्मने सर्वलोकशरण्याय श्रीनृसिंहाय मङ्गलम् शेषिने सर्ववस्तूनां वाञ्छितार्थप्रदायिने संश्रितानां सदा भूयात् श्रीनृसिंहाय मङ्गलम् पवित्राणां पवित्राय प्रापकाय फलात्मने भद्राणामपि भद्राय श्रीनृसिंहाय मङ्गलम् आदिवनषट्कोपाख्यैर्मुनिवर्यैर्महात्मभिः
समर्चिताय नित्याय श्रीनृसिंहाय मङ्गलम् जगज्जन्मादिलक्ष्याय स्वेच्छास्वीकृतमूर्तये विध्वस्ताखिलहेयाय श्रीनृसिंहाय मङ्गलम् ज्ञानानन्दस्वरूपाय ज्ञानशक्त्यादिसिन्धवे बन्धवे सर्वलोकानां श्रीनृसिंहाय मङ्गलम् कायाधवपरित्राण भावितस्तम्भजन्मने ब्रह्मेन्द्रादिस्तुताय स्यात् श्रीनृसिंहाय मङ्गलम् गुणलेशविहीनस्य सर्वहेयास्पदस्य मे मंक्षुक्षन्त्रेऽप्यनन्तान् स्यात् श्रीनृसिंहाय मङ्गलम् श्रीनिवासयतीन्द्रोक्तम् लक्ष्मीन्द्रिहरिमङ्गलम् ये पठन्ति महात्मानस्तेषां भूयात्तु मङ्गलम् श्रीलक्ष्मीनृसिंह देवार्पणमस्तु। अपार करुणा सिन्धो निवारणपरानिमान् विदारय हिरण्याक्ष विदारणनखायुधैः सर्ववेदान्तवेद्याय कारणाय महात्मने सर्वलोकशरण्याय श्रीनृसिंहाय मङ्गलम् शेषिने सर्ववस्तूनां वाञ्छितार्थप्रदायिने संश्रितानां सदा भूयात् श्रीनृसिंहाय मङ्गलम् पवित्राणां पवित्राय प्रापकाय फलात्मने भद्राणामपि भद्राय श्रीनृसिंहाय मङ्गलम् आदिवनषट्कोपाख्यैर्मुनिवर्यैर्महात्मभिः समर्चिताय नित्याय श्रीनृसिंहाय मङ्गलम् जगज्जन्मादिलक्ष्याय स्वेच्छास्वीकृतमूर्तये विध्वस्ताखिलहेयाय श्रीनृसिंहाय मङ्गलम् ज्ञानानन्दस्वरूपाय ज्ञानशक्त्यादिसिन्धवे बन्धवे सर्वलोकानां श्रीनृसिंहाय मङ्गलम् कायाधवपरित्राण भावितस्तम्भजन्मने ब्रह्मेन्द्रादिस्तुताय स्यात् श्रीनृसिंहाय मङ्गलम् गुणलेशविहीनस्य सर्वहेयास्पदस्य मे मंक्षुक्षन्त्रेऽप्यनन्तान् स्यात् श्रीनृसिंहाय मङ्गलम् श्रीनिवासयतीन्द्रोक्तम् लक्ष्मीन्द्रिहरिमङ्गलम् ये पठन्ति महात्मानस्तेषां भूयात्तु मङ्गलम् श्रीलक्ष्मीनृसिंह देवार्पणमस्तु। अपार करुणा सिन्धो निवारणपरानिमान् विदारय हिरण्याक्ष विदारणनखायुधैः सर्ववेदान्तवेद्याय कारणाय महात्मने सर्वलोकशरण्याय श्रीनृसिंहाय मङ्गलम्
शेषिने सर्ववस्तूनां वाञ्छितार्थप्रदायिने संश्रितानां सदा भूयात् श्रीनृसिंहाय मङ्गलम्। पवित्राणां पवित्राय प्रापकाय फलात्मने भद्राणामपि भद्राय श्रीनृसिंहाय मङ्गलम्। आदिवनषट्कोपाख्यैर्मुनिवर्यैर्महात्मभिः समर्चिताय नित्याय श्रीनृसिंहाय मङ्गलम्। जगज्जन्मादिलक्ष्याय स्वेच्छास्वीकृतमूर्तये विध्वस्ताखिलहेयाय श्रीनृसिंहाय मङ्गलम्। ज्ञानानन्दस्वरूपाय ज्ञानशक्त्यादिसिन्धवे बन्धवे सर्वलोकानां श्रीनृसिंहाय मङ्गलम्। कायाधवपरित्राण भावितस्तम्भजन्मने ब्रह्मेन्द्रादिस्तुताय स्यात् श्रीनृसिंहाय मङ्गलम्। गुणलेशविहीनस्य सर्वहेयास्पदस्य मे मंक्षुक्षन्त्रेऽप्यनन्तान् स्यात् श्रीनृसिंहाय मङ्गलम्। श्रीनिवासयतीन्द्रोक्तम् लक्ष्मीन्द्रिहरिमङ्गलम्। ये पठन्ति महात्मानस्तेषां भूयात्तु मङ्गलम्। श्रीलक्ष्मीनृसिंह देवार्पणमस्तु। अपार करुणा सिन्धो निवारणपरानिमान् विदारय हिरण्याक्ष विदारणनखायुधैः सर्ववेदान्तवेद्याय कारणाय महात्मने सर्वलोकशरण्याय श्रीनृसिंहाय मङ्गलम्। शेषिने सर्ववस्तूनां वाञ्छितार्थप्रदायिने संश्रितानां सदा भूयात् श्रीनृसिंहाय मङ्गलम्। पवित्राणां पवित्राय प्रापकाय फलात्मने भद्राणामपि भद्राय श्रीनृसिंहाय मङ्गलम्। आदिवनषट्कोपाख्यैर्मुनिवर्यैर्महात्मभिः समर्चिताय नित्याय श्रीनृसिंहाय मङ्गलम्। जगज्जन्मादिलक्ष्याय स्वेच्छास्वीकृतमूर्तये विध्वस्ताखिलहेयाय श्रीनृसिंहाय मङ्गलम्। ज्ञानानन्दस्वरूपाय ज्ञानशक्त्यादिसिन्धवे बन्धवे सर्वलोकानां श्रीनृसिंहाय मङ्गलम्। कायाधवपरित्राण भावितस्तम्भजन्मने ब्रह्मेन्द्रादिस्तुताय स्यात् श्रीनृसिंहाय मङ्गलम्। गुणलेशविहीनस्य सर्वहेयास्पदस्य मे मंक्षुक्षन्त्रेऽप्यनन्तान् स्यात् श्रीनृसिंहाय मङ्गलम्। श्रीनिवासयतीन्द्रोक्तम् लक्ष्मीन्द्रिहरिमङ्गलम्।
ये पठन्ति महात्मानस्तेषां भूयात्तु मङ्गलम्। श्रीलक्ष्मी नृसिंह देवार्पणमस्तु।